व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य विचारः चलति। अद्य पूर्वं प्रकृत्यैकाच् इति सूत्रस्य व्याख्यानं जायमानं विद्यते। एतस्मिन् सूत्रे काशिकाकारः स्वीयं विवेचनं विदधाति यत् एकाच् यद् भसंज्ञकम् अंगम तत् इष्ठेमेयस्सु परतः प्रकृत्या भवति। एवं भूता यह एकाच् शब्दः भसंज्ञकः अंगरूपः तत्प्रकृतिभावं लभते इष्ठन् इमनिच् यसुन् इत्येतेषु प्रत्ययेषु परेषु। अत्र प्रयोगः भवति स्रजिष्ठः स्रजीयान् स्रजयति। शब्दः वर्तते स्रग्विन्। अत्र स्रज धातोः विनि प्रत्ययः अस्माया मेधसा इत्यादि सूत्रेण विनि प्रत्ययः तेन स्रग्वी स्रग्विणौ स्रग्विणः इति रूपं चलति। अत्र अतिशयेन स्रग्विन् इति विग्रहे यदा इष्ठन् प्रत्ययः ईयसुनु प्रत्ययः भवति तस्याम् अवस्थायाम् अत्र किं जायते? अत्र स्रग्विन् इष्ठ स्रग्विन् ईयस ईयस् इत्यवस्थायाम् एकं सूत्रं वर्तते विन्वतोर् लुक्। इष्ठन् प्रभृति प्रत्ययेषु परेषु विन् इत्यस्य मतुप् इत्यस्य च लोपः भवति। तेन अत्र विन् इत्यस्य लोपः जायते। स्रज इष्ठ इति भवति। वर्णसम्मेलने स्रजिष स्वादिकारे सजिष्ठः ईयुसुन् प्रत्यये स्रजीयान् एवमेव स्रग्विन् इत्यत्र स्रग्विणम् आचष्टे इति विग्रहे तत्कृतजा चष्टे यदा णिच् प्रत्ययः भवति अत्र अणाविष्ठवत् इत्यनेन इष्ठवत् भावः जायते। तेन इष्ठवत् भावः सत्त्वात् अत्रापि विन्वतोर् लुक् इति सूत्रेण तत्र विन् भागस्य लोपः भवति। तेन सृजयति इति रूपं जायते। सृगवत् इत्येतस्य तु मत्पन्तस्य सृग्वत् इत्येतस्य तु मत्पन्तस्य सृचिष्ठः सृचीयान् सृचिष्ठः सृचीयान् सृचयति इति भवति। अत्र सृग्वान् इति शब्द सृग्वत् इति शब्दः मतुप् प्रत्ययान्तः वर्तते। अत्रापि यदा इष्ठन् प्रत्ययः ईयसुन् प्रत्ययः भवति तदा विन्मतोर् लुक् इति सूत्रेण मतुपः लुक् भवति। अत्र भसंज्ञायां सत्यां
अत्रापि अनेन सूत्रेण सृच इत्यस्य यथा स्रज इत्यस्य प्रकृतिभावानेन सूत्रेण भवति प्रकृतिभावस्य सत्त्वात् अत्र टेः इति सूत्रेण टेर्लोपो न जायते इति प्रकृतिभावस्य अत्र फलं वर्तते। एकाचित् किं वसुमत् इत्येतत् वसिष्ठः अतिशयेन वसुमान् इति विग्रहे यदा वसुमत् शब्दात् इष्ठन् प्रत्ययः भवति तो वसुमत् इष्ठन् इति बजायते। विन्वतोर् लुकितेन मतुप् लुक् भवति वस इष्ठ इति भवति। भवसंज्ञायां जातायां स घटकस्य अकारस्य लोपे वस वस इष्ठ सम्मेलन वर्ण सम्मेलनस्य वसिष्ठः इति भवति। अत्र वसु एकाच नास्ति अतः अत्र प्रकृतिभावः न भवति। एवं युनिच तत्र ईयसुन् प्रत्ययस्य असीयान् इति भवति। अग्रे तावत् एकं वार्तिकं वर्तते प्रकृत्याके राजन्य मनुष्य युवान् युवानः क्षमतां प्रकृत्याके राजन्य मनुष्य युवानः तात्पर्यं किं वर्तते अके अके इत्युक्ते पूय प्रत्ययः वुन् प्रत्ययः शुन् प्रत्ययः अर्थात यत्र अक इति भवति तत्र वुन् प्रत्यय भूय प्रत्यय शुन् प्रत्यय एतेषु प्रत्ययेषु तावत् उ इति अवशिष्यते उ इत्यस्थाने योर्नाकृतेन अक आदेशः भवति। तेन अके इत्युक्तं वर्तते। अके प्रत्यये परतः राजन्य शब्दः मनुष्य शब्दः युवन शब्दः एतेषामपि प्रकृतिभावः भवति। अर्थात् तत्रापि टेर्लोपः टेः इत्यस्य प्रवृत्ति लोपाय न भवति इत्यर्थः। अत्र प्रयोगः वर्तते राजन्यानां समूहः राजन्यकम् अत्र राजन्यान् तस्य समूहः इति सूत्रेण अत्र प्रत्ययः भवति। अत्र गोत्रोक्षोष्ट्रो रभ्र इत्यादिना सूत्रेण भूय प्रत्ययः समूहार्थे। पूर्वं तत्र राजन शब्दात् एवमेव तत्र यत् प्रत्ययः राजश्वशुरात् यत् इति सूत्रेण तेन राजन्य इति शब्दः राज्ञः अपत्यं राजन्यः। एवमेव मनुष्यः मनोरपत्यं मनुष्यः एवं युवन शब्दः। तो राजन्यनाम समूहः मनुष्याणां समूहः एवं रूपेण अत्र विग्रहः भवति। एवं युवां समूहः अत्र सर्वत्र अत्र भूय प्रत्ययः तत्र मनुष्याणां समूहः मानुषकः इति भवति मनुष्यकम् इति क्षमतां मनुष्यकम् इति भवति। अत्र राजन्यानां समूहः राजन्यकम् मनुष्याणां समूहः मनुष्यकम् अत्र प्रकृतिभावः चेत् न स्यात् तर्हि किं स्यात्। यतो हि राजन्य इत्यत्र टी अपि या घटकः अकारः मनुष्य इत्यत्रापि टी या घटकः अकारः तर्हि तस्य तु लोपे सत्यपि न कश्चन दोषः। राजन्यकं मानुष्यकम् इति रूपं स्यादेव तर्हि किमर्थम् अत्र प्रकृतिभावस्य विधानम् अत्र वर्तते इति प्रश्नः जागर्ति। तदा उच्यते आपत्यस्य च तद्धिते नाति अनेन सूत्रेण यकारस्य लोपस्य आपत्तिः भवति प्रकृतिभावात् न भवति इत्यर्थः। योनो भावः यौवनिका अत्र भाव अभावे अर्थे अत्र भूय प्रत्ययः वर्तते। मनोज्ञात्वादित्वात् भूय मनोज्ञादिभ्यः सूत्रेण अत्र भूय प्रत्ययः। तेन आद्वृद्धौ सत्तां यौवन अक तत्र यौवनिका
तो यौवनकः इति यौवनक इति भवति स्त्रीत्व विवक्षायां टापिशति यौवनका प्रत्यासात् पूर्वदाप्यसुपः इति सूत्रेण इत्वे सति यौवनिका इति भवति। अत्र यौवन अकित्यवस्थायां प्रकृतिभावो भवति प्रकृत्येकाचिति सूत्रेण तेन अत्र नस्तः इति सूत्रेण टिलोपो न जायते एवं रूपेण एतत् सूत्रस्य व्याख्यानं भगवता अत्र काशिकाकारेण कृतं वर्तते। अधुना वयं पश्यामः भाष्यग्रन्थं। भाष्यकारः एतद्विषये कीदृशं स्वीयं विचारं प्रस्तौति तावत् विचारयामः। भाष्यकारः अत्र कथयति प्रकृत्यैकाजिति किम् इष्टमेयस्सु आहोष्वित् अविशेषेण। अत्र प्रकृत्यैकाचिति सूत्रं यद् वर्तते तत् इष्ठन् इमनिच ईयसुन् इत्येतेषु प्रत्ययेषु परे एव प्रकृतिभावं विदधाति अथवा विशेषेण यस्मिंश्चित् प्रत्यये परे अत्र प्रकृतिभावः भवति इति प्रश्नः जायते। तत्र प्रश्नस्य उपरि अपि तत्र भवति किञ्चातः किमपि भवेन्नाम इष्ठन् इमनिच ईयसुन् प्रत्ययेषु परेषु प्रकृतिभावः स्यात् अथवा कस्मिन्नपि प्रत्यये परे भवेत्। अत्र कः दोषः? अत्र वस्तुतः अयं प्रश्नः कथं जातः? प्रश्नः एव कथं? यतो सूत्रं तु वदत्येव यत् इष्टन्मेयस्सु एतेषु प्रत्ययेषु परतः अत्र यः शब्दः वर्तते स प्रकृतिभावो भवति। तर्हि प्रश्नः कथं तत्र आगतः? तत्र एवं कैयटः वदति किं प्रत्यासत्याश्रयेण इष्टन्मेयसः अपेक्षन्ते अथ व्याप्त्याश्रयेण तद्धितः। यतोहि प्रकरण प्राप्तम् अत्र इष्ठन् इमनिच ईयसुन् एते प्रत्ययः वर्तन्ते। यत् साम्प्रतिकं प्रकरणं वर्तते मुख्यं प्रकरणं तद्धित प्रकरणं वर्तते। तर्हि अत्र द्वयोः अर्थयोः सम्प्राप्तिः जायते। इष्ठन् इमनिच ईयसुन् प्रत्ययेषु परेषु प्रकृतिभावः भवति प्रकृतेः अथवा यत् किमपि यत् कस्मिंश्चित् तद्धिते प्रत्यये परे भवति इति प्रश्नः अत्र जातः। तत्र प्रश्नः भवति यदि अविशेषेण तद्धिते प्रत्यये परे प्रकृतेः प्रकृतिभावः भवति तर्हि स्वीखीशौवम् अत्रापि दोषः स्यात्। अधुना अत्रापि प्राप्नोति। अधुना इत्यत्र कथं प्राप्नुयेत्? स्वी श्वी शौवम् इत्यत्र कथं प्राप्नोति? अत्र विचारः करणीयः। अत्र स्ववान् इति शब्दः वर्तते। स्ववान् इति शब्दात् यदा स्वन शब्दात् अत्र स्वी इति भवति, खन शब्दात् खी इति भवति, एवमेव श्व शब्दात् अण् प्रत्यये कृते सति शौवम् इत्यपि भवति। इदानीमिति अधुना अत्र एवं अस्मिन्निति अधुना एवं रूपेण अत्र प्राप्नोति। तदा उच्यते अत्र भवता यानि उदाहरणानि अत्र प्रदर्शितानि तत्र स्वीखिनौ एव नास्तः। स्वीखिन् एतेषामेव स्थितिः नास्ति, अर्थात् स्विन् खिन् एतेषां स्थितिः नास्ति। कथम् उक्तम् एतत्? एकाक्षरात् कृतो जाते सप्तम्यां न च तौ स्मृतौ। एकाक्षरात् अत्र जातेः कृतः प्रत्ययः तस्य सप्तम्यां विभक्तौ न तौ स्मृतौ, अर्थात् उभयोः प्रतीति सप्तम्यां विभक्तौ न भवति।
यतो हि अत्र स्वशब्दात् प्रत्यय इन प्रत्यय कृते सति यदा प्रकृति भाव स्यात् तदा अत्र यसित इति लोपः न भवेत्। एवं शुनः भावः शौवम् या शुनः विकारः शुनः अवयवो वा इत्यत्र विप्राणिङ्गत्वात् अत्र ऐ प्रत्यय कृते सति न सदिति टिलोपः न स्यात्। तेन श्वी खी एवमेव शौवः एतेषां प्रयोगाणां सिद्धिः न भवितुमर्हति प्रकृतिभावे सति। अधुना इत्यत्रापि इदमा इत्यस्थाने अधुना प्रत्यये कृते सति तत्र परतः अत्र ईशादेशस्य यशेत् इति लोपः न प्राप्नुयात्। अतः तत्र प्रवृत्तिः न भवति एवं रूपेण अत्र प्रतिपादितम्। शौवम् इत्यत्रापि तथैव वर्तते। अत्र श्वन शब्दात् यदा अण् प्रत्ययः टिलोपे सति शौवम् इति रूपं जायते अत्र तु टिलोपम् एव न स्यात् प्रकृतिभावे सति। टिलोपं बाधित्वात् परत्वात् वृद्धि प्राप्ता द्वारादीनां च इत्यनेन प्रतिषेधः स्यात्। ऐजागमश्च अत्र क्रियते। अत्र आदिवृद्धे द्वारादीनां च प्रतिषेधः ऐजागमश्च क्रियते। तत्र एकास्त्वाभावात् अत्र टिलोपः न भवति। एवं रूपेण अत्र प्रतिपादितं वर्तते। अग्रे तावत् भाष्यकारः कथयति यह तर्हि प्राप्नोति द्रव्यम्। द्रव्यम् तत्र प्राप्नोति। यस्य इत्यादौ प्रगृहातः द्रव्यम् इत्यत्र यस्य इति सूत्रेण तस्य प्राप्तिर्न भवति प्रकृतिभावसत्त्वात्। यस्य इति यस्य लोप प्राप्ति तस्य प्रकृतिभावः। द्रव्य इत्यत्र आपस्तस्थिते नाति इति सूत्रेण यकारस्य लोपः प्राप्नोति तस्य प्रतिषेधः भवति। अत्र न चैतानि यस्य इत्यादौ। एवं रूपेण अयं विचारः अत्र भगवता भाष्यकारेण विहितः। अग्रे तावत् यतो यत् द्रव्य शब्दः निष्पद्यते कथम्। अत्र द्रव्य शब्दः अत्र द्रोर्विकारः इति विग्रहे अत्र द्रोश्च इति सूत्रेण यत् प्रत्ययः भवति तेन द्रव्य इति शब्दः निष्पद्यते। अत्र ओर् गुणः इति सूत्रेण गुणे अथ च वान्तो प्रत्यय इत्यनेन अवादेशे कृते सति अत्र द्रव्य शब्दः निष्पद्यते। अत्र वापस्तस्थिते नाति इति यकारस्य लोपस्य प्रसक्तिः स्यात् तत्र कृतिभावः न स्यात् इत्येवम् अत्र विप्रतिपत्तिः दत्ता। एवमपि श्रियै हितः श्रियः ज्ञादेवता अस्य स्थालीपाकस्य इति ज्ञः स्थालीपाकः अत्रापि प्राप्नोति। श्रियै हितः श्रियः अत्र जो श्री शब्दात् अत्र छ प्रत्ययः भवति। छ प्रत्यय परे अत्र शीघटकस्य ईकारस्य प्रकृतिभावः चेत् स्यात् तर्हि अत्र किं भवेत्। अत्र यस्येति च इति लोपः न प्राप्नुयात्। एवमेव ज्ञादेवता अस्य इति ज्ञः अत्र अण् प्रत्ययः अत्र ज्ञाघटकस्य आकारस्य लोपस्य अप्रसक्तिः स्यात् यस्येति च इति सूत्रेण। फलतः अत्र इयङः प्राप्तिः न भवितुमर्हति। अथ इष्ठन् मेयस्सु प्रकृतिभावे किम् उदाहरणम्। यदा इष्ठन् प्रत्यय इमनिच प्रत्यय ईयसुनु प्रत्यय हो तर्हि प्रकृतिभावस्य उदाहरणं किं वर्तते। ते प्रेयान् प्रेष्ठः अतिशयः प्रियः इति प्रेयान् अतिशयः प्रशस्यः इति प्रेष्ठः या अत्र अतिशय प्रियः इति प्रेयान् प्रेष्ठः उभयत्र भवति।
अत्र किं जायते? प्रादीनाम् असिद्धत्वात् न भविष्यति इति उक्तं वर्तते। नहि तदस्ति एतत् प्रयोजनं प्रादीनाम् असिद्धत्वात्। प्रादीनाम् असिद्धत्वात् अत्र न भवति। कथं प्रादीनाम् असिद्धता? एतद्विषये कैयटः कथयति। असिद्धत्वात् एव एकाच्त्वाभावात्। यदा एक तत्र असिद्धत्वं भवति तदा एकाच्तत्वं न भवति। तेन प्रकृतिभावोऽपि अत्र न स्यात्। नापि टिलोपः स्थान्याश्रय अत्र टिलोपः प्राप्नोति इति कश्चन वदति। तदा उच्यते विप्रतिषेधे तावत् असिद्धत्वाभावस्य ज्ञापितत्वात् परत्वात् प्रादिषु कृतेषु तेषाम् असिद्धत्वेन अविद्यमानत्वात् न स्वाश्रयः नापि पराश्रयः टिलोपः प्राप्नोति। तात्पर्यं किं वर्तते? अर्थात यह दोषः अत्र दत्तः यत् स्थान्याश्रयः टिलोपः अत्र प्राप्नुयात्। अर्थात यस्येति चेति सूत्रेण टिलोपः स्यात्। तदा उच्यते विप्रतिषेधे तावत् असिद्धत्वाभावस्य ज्ञापितत्वात्। अर्थात तुल्यबल विरोधे तत्र असिद्धत्वं न भवति। असिद्धत्वाभावस्य ज्ञापितत्वात् परत्वात् प्रादिषु कृतेषु। परत्वात् यदा प्रादयः आदेशः कृताः स्युः तेषाम् असिद्धत्वेन अविद्यमानात्। तेषाम् असिद्धत्वेन अविद्यमानात् न स्वाश्रयः नापि पराश्रयः अत्र टिलोपः। पराश्रयः इत्यत्र इष्टनेयसु इतेषु परेषु तत्र अपरेण टिः इति सूत्रेण भवितुमर्हति। श्रेयान् इति प्रयोगस्य विषये कैयटः वदति। असिद्धाधिकारात् बहिः श्राद्ध विधानात् असिद्धत्वावयसस्य सिद्धत्वं भवति। अग्रे तावत् वार्तिकं जायते। प्रकृत्यैकाजिष्ठे मेयस्सु चेदेकाच उच्चारण सामर्थ्यात् अवचनात् प्रकृति भावः। अर्थात एकाच या प्रकृति तस्य प्रकृति भावः चेत इष्ठन् इमनिच ईयसुन प्रत्ययेषु परेषु भवति चेत तन्न भवितुमर्हति। कथं? किं कारणम्? उच्यते एकाच उच्चारण सामर्थ्यात् अंतरेणापि वचनं प्रकृति भावः भविष्यति। अर्थात यह एकाच समुदायः वर्तते तत्र चेत आचः लोपः स्यात् तर्हि तस्य उच्चारणमेव न भवितुमर्हति। नहि व्यञ्जनस्य उच्चारणमपि सम्भवति। व्यञ्जनस्य उच्चारणमपि न भवितुमर्हति स्वरं विना। उच्चारण सामर्थ्यात् अत्र प्रकृत्यैकाच इति वचनं विनापि अत्र प्रकृतिभावः स्वयमेव स्यात्। तर्हि किमर्थम् एतत् सूत्रम् इति कश्चन वदति। तदा उच्यते विन्मतोस्तु लुगार्थं प्रकृतिभावो वक्तव्यः। अर्थात यदा मतु प्रत्ययः विन प्रत्ययान्तात् क्षम्यतां तत्र यदा अत्र विन प्रत्ययान्तात् मतु प्रत्ययान्तात् इष्ठन् ईयसुन् प्रभृतयः प्रत्ययाः भवन्ति तदा तेषु परेषु अत्र विन मतोर लुक इति सूत्रेण विन प्रत्ययस्य मतु प्रत्ययस्य लुक भवेत् तदर्थम् अत्र प्रकृतिभावः करणीयः इति तस्य उदाहरणं वदति। यथा सृग्वितरः सृजीयान् सृगितमः सृजिष्ठः सृग्यवत्तरः सृचीयान् तत्र सृग्वत्तमः सुचिष्ठः एवं रूपेण अत्र स्वरूपं दत्तं वर्तते। अत्र सृग्वितरः अत्र विन प्रत्ययान्तात् सृग्वि शब्दात् सृग्विन शब्दात् अत्र तर प्रत्यय अनयोः सृग्विणोः तत्र अनयोः अत्र सृग्वि
विशिष्टः एवं रूपेण अत्र श्रग्गितरः अनयोः तत्र अतिशयः श्रग्वी इति श्रग्वितरः एवं सृजीयान ईसुन प्रत्यय अतिशयः श्रग्वी इति सृजीयान इति भवति एवं एतेषु तत्र श्रग्वी श्रेष्ठः इति श्रग्वितमः एवं इष्ठन् प्रत्यय सृजिष्ठ इति भवति एवं श्रग्वी तत्र श्रग् शब्दात् मतु प्रत्यय श्रग्वत् इति भवति तत्रापि तरप् प्रत्यय कृते सति अत्र तादृशं स्वरूपं भवेन्नाम तदर्थम् अत्रापि एतस्यापि स्थितिः वर्तते अत्रोच्यते यत् श्रग्वत्तमः श्रुचिष्ठः श्रग्वत्तरः अत्र श्रग् सदा श्रग्वत्तरः इति एवमेव श्रुच शब्दात् श्रुचीयान इति एवमेव श्रग्वत्तमः श्रुचिष्ठः अत्र एतेषु परेषु अत्र एतस्य स्थितिः वर्तते अत्र सम्यक्तया प्रतिपादितं यत् इष्ठन् ईयसुन् ईमनिच एतेषु प्रत्ययेषु परेषु एव विन् प्रत्ययस्य सृग्विन् इत्यादौ मतु प्रत्ययस्य सृज्वान् इत्यादौ लोपार्थम् अत्र प्रकृतिभावः कथनीय इति उक्तिः वर्तते तस्य उदाहरणानि अपि दत्तानि सन्ति प्रश्नः अत्र भवति ननु च विन्मतोर्लुक् टिलोपं बाधिष्यते अर्थात् विन् इति भागस्य मतुप् इत्यत्र मत इति भागस्य टिलोपेनैव स्थितिः भवितुमर्हेत् अतः अत्र तावत् टिलोपः एतेषां बाधकः स्यात् तर्हि किं तेनैव सिद्धे चेत् तर्हि प्रकृतिभावस्य का आवश्यकता इति प्रश्नः उच्यते कथम् अन्यस्य उच्यमानम् अन्यस्य बाधकं स्यात् अन्यस्य उच्यमानम् अन्यस्य बाधकं कथं भवितुमर्हेत् तदा उच्यते असति खल्वपि संभवे बाधनं भवति अर्थात् असति खल्वपि अविद्यमानेपि तस्य संभवे बाधनं भवति चेत् संभवः अस्ति तर्हि बाधनं भवति अस्ति संभवः यद् उभयं स्यात् अत्र संभवार्थे यत्र उभयोः कथनं यद् वर्तते तद्रीत्या अर्थात् टिलोपेनापि अपहारः भवितुमर्हति अथ च विन्मतोर्लुक् इत्यादिनापि कार्यं भवितुमर्हति उभयं संभवं तदा बाधनं भवति यथैव खल्लोपि विन्मतोर्लुक् टिलोपं बाधते एवं न स्थिते इत्येतद् बाधेत यतरो नौ ब्रह्मीयान् ब्रह्मवत्तरा तरः इति तावत् एतस्य उदाहरणम् अत्र दत्तं वर्तते यथा ब्रह्मन् शब्दात् ईयसुन् प्रत्ययः भवति अत्र ब्रह्मन् घटकस्य टेः इन् इत्यंशस्य लोपः जायते न सदिते सूत्रेण ब्रह्मवत्तरः अत्र न भवति तो ब्रह्मीयान् अतिशयेन ब्रह्मवान् एवं ईयसुन् मतुपि कृते न सदिते लोपे सति ब्रह्मीयान् इति भवति यदा न करोति तथा न भवति यत्तावत् उच्यते कथम अन्यस्य उच्यमानम् अन्यस्य बाधकं स्यात् यतो यत्र कार्यं भिन्नं भिन्नं वर्तते प्रकृति काच इति सूत्रं यद् वर्तते तत् केवलम् एकाच रूपा या प्रकृति तस्य प्रकृतिभावं विदधाति एवं तच्च अत्र टीलोपः यः भवति तर्हि अन्त्यस्य टी भागस्य लोपं विदधाति तर्हि भिन्न स्वरूपं समान उद्देश्यके समान कार्ये बाध्यबाधा भवति
अवति भिन्नोद्देश्यकम् अथ च भिन्न स्वरूपं वर्तते तर्हि बाध्यबाधक भाव कथं स्यात् इति प्रश्नः। तदैव एतत् कथनं वर्तते कथम अन्यस्य उच्यमानम् अन्यस्य बाधकं स्यात् इति। तद्विषये उच्यते इदं तावत् अयं प्रष्टव्यः यदि तैः विन्वितोर्लुक् उच्येत किम हि स्यात्, अर्थात केवलं यदा विन्मतोर्लुक् भवे नाम तर्हि अत्र किम स्यात्। उच्यते टिलोपः स्यात्। तत्र उच्यते टिलोपश्चेत् न प्राप्ते इति न्यायेन अत्र टिलोपे विन्मतोर्लुक् आरभ्यते तस्य बाधकः स्यात्। यावत् तावत् उच्यते असति तदा एवं उच्यते चेत् तर्हि किं स्यात्। टिलोपश्चेत् न प्राप्ते टिलोपे विन्मतोर्लुक् आरभ्यते तस्य बाधकः भवति। न ये न प्राप्ते ये विधिराय तस्य बाधकः भवति येन तस्य बाधकत्वं भविष्यत् तस्य। किन्तु अत्र एवं नास्ति। असति खल्वपि संभवे बाधनं भवति एवम् अपि उच्यते। बाधन तत्र असति खल्वपि संभवे अविद्यमानेपि तस्य संभवे बाधनं भवति। अस्ति च संभवः यत् उभयं स्यात्, उभयोः प्रवृत्ति स्यात् इति एवं संभवं वर्तते। तजा उच्यते सत्यपि संभवे बाधनं भवति। किंचिदपि सत्यं एवं रूपेण अत्र उच्यते यदपि उच्यते असति खल्वपि संभवे बाधनं भवति, अर्थात विद्यमाने असति खल्वपि संभवे अविद्यमानेपि बाधनं भवति। अत्र तु संभवः यत् उभयोः संप्राप्तिः स्यात्। कथमिति उच्यते सत्यपि संभवे बाधनं भवति। कथं सत्यपि संभवे बाधनं भवति। यथा सर्वेभ्यो ब्राह्मणेभ्यो दधि दीयतां तक्रम कौंडिन्याय। अत्र सर्वे ब्राह्मणो इति ब्राह्मणपदेन कौंडिन्यस्यापि ग्रहणं भवति। तेन तस्मै तक्रदानं पूर्वं स्यात् अनन्तरं दधिदानं स्यात्। तत्र तक्रदानेन दधिदानस्य बाधनं विनैव दधिदानं भवितुमर्हति। तथा ब्राह्मणेभ्यः दधिदीयतां तक्रं कौंडिन्याय इति सत्यपि संभवे दधिदानस्य तक्रदानं निवर्तकं भवति। संभवे सत्यपि अत्र निवर्तनं भवितुमर्हति। एवं इहापि सत्य संभयत् विन्मतोर्लुक् स्यात् टिलोपो वा त्रिलोपं बाधिष्यते। किन्तु यदुच्यते यथैव खल्व विन्मतोर्लुक् टिलोपं बाधते एवं न स्थिते इत्येवपि बाधेत तदा उच्यते न बाधते। किं कारणं येन न प्राप्ते इत्यस्य बाधनम्, अर्थात येन न प्राप्ते इति परिभाषा तस्य बाधनं भवति। फलतः अत्र न प्राप्ते टिलोपे विन्मतोर्लुक् आरभ्यते न स्थिते तस्मिन् पुनः प्राप्ते च एतस्य स्थितिः स्यात्। तदा उच्यते एवं न। अतो हि अथवा इत्यनेन उच्यते पुरस्तादपवादः अनन्तरान् विधीन् बाधन्ते नोत्तरान्। पूर्वपठिताः ये अपवादाः सन्ति ते अव्यवहितान् परान् विधीन् बाधन्ते। फलतः अत्र विन्मतोर्लुक् टिलोपं तु बाधिष्यते किन्तु न स्थिते टिलोपस्य बाधनं न भवितुमर्हेत्। तदर्थं प्रकृत भाव विधानाय एतत् सूत्रम् आवश्यकं भवति इति प्रतिपादितम्। अत्र तावत् कैयटस्य विचारः अतीव तत्र वर्तते। न प्राप्ते इति प्रतीकमादाय अत्र वर्तते कैयट व्याख्यानम्। यद्यपि विषय भेदेन टिलोपः भिन्नः तथापि अनपेक्षित विषय भेदं टिलोप शास्त्रं येन न प्राप्ति न्यायेन लुका बाध्यते।
यद्यपि विषय भेदेन टिलोपः भिन्नः वर्तते न स्तह्यते इति लोपात् तथापि अनपेक्षित विषय भेदम टिलोप शास्त्रम। अनपेक्षित विषय भेदम अर्थात यत्र विषय भेदः अपेक्षितः नास्ति तत्रापि एवं भूतम टिलोपम येन न प्राप्ति इत्यनेन। अर्थात यस्य विधेः अवश्यं प्राप्तो यो विधि आरभ्यते स तस्य बाधकः भवति इत्येव रूपेण तस्य तात्पर्यं जायते। फलतः अत्रापि येन न प्राप्ति इत्यनेन विन्मतोर्लुक इति सूत्रेण न स्तह्यते टिलोपः बाध्यते इत्यर्थः। तेन सृजीयान इत्यादौ अस्मिन् अंगे सांप्रतिकी भाविनी च इति टिलोप प्राप्तिः इत्यत्र सांप्रतिक इत्यत्र टिलोप प्राप्तिः भवति, भाविनी इत्यत्र टिलोप प्राप्तिः भवति। पटिष्ठादौ सावकाशः लुका संभवे एवं तत्र पटिष्ठा अर्थात पटु शब्दात् अत्र इष्टुन् प्रत्यय कृते सति अत्र सावकाशा लुका बाध्यते। अत्र तस्य भिन्नन्तस्य अत्र तेन सृजीयान् इत्येतस्मिन् अंगे सांप्रतिकी भावनी च टिलोप प्राप्तिः पटिष्ठादौ सावकाशा लुका बाध्यते अर्थात विन्मतोर् लुका इति सूत्रेण तस्य बाधा भवति। तेन भिन्नन्तस्य नान्तत्वात् न स्तह्यते इत्ययमपि टिलोपः लुकाः बाध्यते। मतोस्तु लुका न स्तह्यते इति टिलोपः न बाध्यते। ननु किमुचितं न स्तह्यते इत्यस्मिन् पुनः प्राप्ते च अप्राप्ते च इति। यावतां मतोर्नान्तत्वाभावात् अप्राप्ता एवं न स्तह्यते इति टिलोपः भवति। तदा उच्यते अयं दोषः नास्ति। मतु प्रत्ययः नकारान्त अनकारान्ताच्च विधीयते। नकारान्तो विदृश्यते अनकारान्तो विदृश्यते। तत्र यद्यपि अकृते मतुब लुकि न स्तह्यते टिलोपः न प्राप्नोति तथापि कृते मतुब लुकि प्राप्नोति। तेन एकदेशिक विकृतं चानन्यात्वात् अन्यवत् इति चेत् यदेव अंगम ब्रह्म वदिति तदेव ब्रह्मन् तदेवम् अभेदाश्रयेण इदम उक्तम प्राप्ते च इत्यवरूपेण अत्र विचारः वर्तते। अग्रे तावत् भाष्यकारः एतस्मिन् सूत्र विषये कथयति यदि तर्हि विन्मतोर्लुक टिलोपं बाधते। टिलोपं न स्तह्यते टिलोपं बाधते। यथा पैष्ठ तर्हि पैष्ठ इति न सिद्ध्यति पयसिष्ठ इति प्राप्नोति। कथं यथा लक्षणम् अप्रयुक्ते पैष्ठ इति शब्दः पयस्विन् शब्दात् अत्र इष्ठन् प्रत्ययः भवति। पयस्विन् इति विनि प्रत्ययान्तः शब्दः। अत्र इष्ठन् प्रत्यये परे विन इत्यस्य लोपः भवति। पयस इष्ठ इति भवति। अत्र टिलोपे कृते सति पैष्ठ इति रूपं जायते। अत्र विनः लुकि कृते अत्र पयस इत्यत्र असः लोपः न भवितुमर्हति। अतः कृतेपि विल्लोपे कृतेपि भवति पैष्ठ इति इत्यत्र अन्यथा पयसिष्ठ इति प्राप्नुयात्। एवमेव प्रकृत्याके राजन मनुष्य युवानः अके प्रकृत्या भवन्ति। अर्थात मुय प्रत्यय से अक इति रूपं जायते तस्मिन् परे अत्र प्रकृतिवद् भावः भवति। तेन राजन्यकं मानुष्यकं यौवनिका इत्यादि रूपाणि भवन्ति। इत्थम् एतस्य सूत्रस्य व्याख्यानम् अत्र सञ्जातम्। अग्रे तावत् सूत्रं भवति न म पूर्वोपत्ये वर्मणः। एतस्य सूत्रस्य विषये अत्र काशिकाकारः किं वदति तावत् पूर्वं पश्यामः। काशिकाकारः एतस्य सूत्रस्य विषये कथयति यत् म पूर्वः यः अन् यथा अवर्मण अत्र अणि परतः अपत्येर्थे न प्रकृत्य अपत्यार्थे यदा अण भवति तस्मिन् परे प्रकृतिभावः भवति।
यथा सुषम्णः सुसाम्णः अपत्यम सौषामः अत्र प्रतिभाव से अभावात् अत्र अन इति भागस्य अत्र लोपः भवति अल्लोपो न इति सूत्रेण तेन सौषामः इति भवति एवमेव चान्द्रं सामः इति भवति तत्र चान्द्रसामः इति भवति मपूर्व इति कम् अर्थात् मपूर्वः स्यात् अत्र चन्द्रसामन् शब्दः वर्तते चन्द्रसामन् शब्दात् चान्द्रसामः इति भवति अण् प्रत्ययकृते सति मपूर्व इति किं सौत्वनः अत्र मपूर्वं नास्ति अपत्ये इति किं चर्मणा परिवृतः रथः चार्मणः अत्र परिवृतार्थे अत्र वर्तते न तु अपत्यार्थे वर्तते इति प्रवृत्ति न भवति तो एवं अग्रे तावत् विचारः पुनः प्रवर्तते मपूर्व इति किं मपूर्व इति कथं कथं सौत्वनः इति प्रयोगः दत्तः अपत्ये इति किं चर्मणा परिवृतः चार्मणः इति अत्र न स्यात् तदर्थम् अपत्य इति कृतम् अवर्मणः इति कथं चक्रवर्मणः अपत्यम् इत्यत्र टिलोपः न स्यात् तदर्थम् अत्र एवम् उक्तं वर्तते मपूर्व प्रतिषेधे वा हितनाम्न इति वक्तव्यम् इति वार्तिकम् अत्र पठितं वर्तते मपूर्व प्रतिषेधः यदा भवति तर्हि हितनाम्न इति हितनामन् शब्दस्यापि तत्र ग्रहणं करणीयम् हितनाम्नः अपत्यं हैतनामः हैतनामानः यदा टिलोपः भवति तर्हि हैतनामः यदा टिलोपः न भवति तर्हि हैतनामानः इति भवति तो एवं रूपेण अत्र विचारः सञ्जातः तावत् काशिका ग्रन्थे भाष्यकारः अत्र बहु अधिकं न वदति सामान्येनैव एतत् सूत्रस्य व्याख्यानं विदधाति म पूर्वात् प्रसेधे वा हितनाम्न इति वक्तव्यम् अर्थात् हितनामन शब्दात् विकल्पेन प्रतिभावः भवति इत्यर्थः हितनामन् इति शब्दः वर्तते हैतनामः हैतनामानः तो एवं उच्यते म पूर्वात् प्रसेधे वा हितनाम्नः इति वक्तव्यम् हैतनामः हैतनामानः अत्र विकल्पेन टिलोपः भवति अण् प्रत्ययः अपत्यार्थे अण् प्रत्ययः हैतनाम्नः अपत्यं पुमान् इति विग्रहे अत्र यदा अण् प्रत्ययः अत्र अनिति टेर् लोपे सति हैतनामः इति भवति यदा टिलोपः नास्ति तदा हैतनामानः इति भवति आरोहितो वा हैतनामः आरोहितः अपि हैतनामः कथ्यते तेन आरोहितो वै हैतनामानः एवं समानो हैतनामः यः समानः भवति सोऽपि एवं अत्र कथितं वर्तते हैतनामः हैतनामानः हैतनामानः समानः नाम समानः हैतनामः समानः हैतनामानः उभयत्र एवं स्थितिः वर्तते अत्र हितनामन शब्दात् अपत्यार्थे अण् प्रत्ययः वर्तते अनिति सूत्रेण तस्य प्रकृतिभावः भवति तो एवं रूपेण एतस्य व्याख्यानम् अत्र सञ्जातम् अत्रै विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।